इयम आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः रूपलाल शर्मा आदौ मुख्य वार्ताः प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना अद्य आभासीय माध्यमेन 75वां अन्तर्जालीय वित्तीय यूनिट इति राष्ट्राय समर्पितम्। प्रधानमन्त्री श्रीनरेन्द्र मोदी श्वः नवदेहल्यां भारतीय कृषि अनुसन्धान संस्थाने प्रधानमन्त्री कृषक सम्मान सम्मेलनं सम्बोधयिष्यति। मध्यप्रदेशः सम्प्रति प्रथमं राज्यं संजातं यत्र हिन्दी भाषा माध्यमेन MBBS इत्यस्मै पाठ्यक्रमाय हिन्दी माध्यमेन पुस्तकानां विमोचनं संजातम्। केन्द्रीय अन्वेषण विभागेन देहली कराधान राजस्व नीतौ कथित भ्रष्टाचार प्रकरणे देहल्याः उपमुख्यमंत्री मनीष सिसोदियाः परिपृच्छार्थम् आहूतः। अपि च उत्तर प्रदेश अधीनस्थ सेवा चयन आयोगस्य प्रारंभिक पात्र परीक्षा प्रकरणे अधुना यावत् उत्तरदात्री समूहस्य 10 जनाः निगडिताः। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य आभासीय माध्यमेन 75वां अन्तर्जालीय वित्तीय यूनिट इत्येतत् राष्ट्राय समर्पितम्। अस्मिन् अवसरे सः एकां जनसभां अपि सम्बोधितवान्। पूर्वं स्वीय व्यय भाषणे वित्तमन्त्रिणा प्रोक्तम् आसीत् यत् स्वतन्त्रतायाः 75वर्ष पूर्णावधौ देशस्य 75 जनपदेषु अन्तर्जालीय वित्तीय तन्त्रस्य स्थापना भविष्यति। एतस्य वित्तीय यूनिट इति एतस्य लक्ष्यं वर्तते यत् डिजिटल वित्तीय प्रणाल्याः लाभः देशस्य प्रत्येकस्मिन् भागे विद्यमान जनेभ्यः स्यात्। एतादृशे अन्तर्जालीय वित्तीय प्रक्रमे भौतिक सौविध्य पुरस्सरं नैकानि डिजिटल सौविध्यानि अपि भविष्यन्ति। प्रधानमन्त्रिणा सबलं प्रोक्तं यत् सर्वकारः न्यूनतम अन्तर्जालीय संरचनया अपि अधिकतम सेवाः प्रदद्यात् इति तस्य लक्ष्यं वर्तते। तेन एतदपि कथितं यत् नवीन भारते वित्तकोषीय सौविध्यानि सर्वे जनाः सरलतया प्राप्स्यन्ति। अस्मिन् अवसरे वित्तमन्त्रिणा निर्मला सीतारमणेन प्रोक्तं यत् विकास लक्ष्याणि प्राप्तुं प्रौद्योगिक्याः प्रयोगः सर्वकारस्य प्राथमिकतायां वर्तते। कार्यक्रमे भारतीय रिजर्व वित्तकोषस्य अध्यक्षः शक्तिकांत दासः प्रोक्तवान् यत् वित्तीय क्षेत्रे प्रौद्योगिक्याः नवाचारस्य च लाभाः सर्वेषां कृते स्युः इत्यस्मिन् विषये विशिष्टं अवधानं क्रियते। प्रधानमन्त्री श्रीनरेन्द्रमोदी श्वः नवदेहल्यां पूसा भारतीय कृषक संस्थाने प्रधानमन्त्री कृषि अनुसन्धान सम्मेलनस्य उद्घाटनं करिष्यति। सम्मेलनेऽस्मिन् आभारतं 13,000+ कृषकाः तेषु च प्रायः 15 कृषि उद्यमिनः भागं ग्रहीष्यन्ति। तत्र प्रत्यक्षरूपेण विभिन्न संस्थानां प्रायः 1,00,000+ कृषकाः कार्यक्रमेऽस्मिन् भागं गृह्णन्ति। कृषि कृषक कल्याण मन्त्री श्री नरेन्द्र सिंह तोमरः उक्तवान् यत् प्रधानमन्त्री 12 देय राशि रूपेण कृषक फ्लैगशिप योजनायाः अन्तर्गतं 16,000 कोटि रूप्यकाणि कृषकेभ्य प्रदास्यति। अनेन सहैव प्रत्यक्ष लाभ हस्तान्तरण माध्यमेन 8 कोट्यतोऽपि अधिक धनराशिः कृषकैः प्राप्स्यते। कृषिमन्त्रिणा इदमपि प्रोक्तं यत् प्रधानमन्त्री रसायन उर्वरक मन्त्रालयस्य कृषि नवोदित उद्यमी सम्मेलनस्य अपि उद्घाटनं करिष्यति। मध्यप्रदेशः सम्प्रति देशे एतादृशं राज्यं संजातं यत्र हिन्दी भाषा माध्यमेन MBBS इत्यस्य चिकित्सकीय पाठ्यक्रमस्य आरम्भो हिन्दी माध्यमेन भविष्यति। अस्मिन् अवसरे गृहमन्त्रिणा अमितशाहेन भोपाले चिकित्सा विज्ञान सम्बद्धानि हिन्दी भाषा माध्यम युक्तानि रचितानि त्रीणि पुस्तकानि
अपि विमोचितानि। अवसरे अस्मिन् तेन प्रोक्तं यत् देशस्य कृते शिक्षा क्षेत्रे अयं पुनर्निर्माणस्य सम्मानस्य च क्षणोऽस्ति। अधुना छात्राः निज भाषा माध्यमेन चिकित्सकीय शिक्षां प्राप्स्यन्ति। तेनोदीरितं यत् विचाराणां प्रक्रिया सर्वादौ मातृभाषायामेव प्रारभते। भारतीय भाषाणां सुदृढीकरणाय असौ महत्वपूर्णः कश्चन पदक्षेपः वर्तते। अनेन विद्यार्थिनः हिन्दी भाषा माध्यमेन शिक्षां ग्रहीष्यन्ति। अस्मिन्नेव अवसरे मध्यप्रदेशस्य मुख्यमंत्री शिवराज सिंह अवादीत यत् प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः संकल्पकारणादेव सम्प्रति हिन्दी भाषी भारतीय जनानां सम्मानम् आविश्वं वर्धितं वर्तते। मुख्यमन्त्रिणा इदमपि प्रोक्तं यत् इटली, चीन, जर्मनी, रूस देशाः स्वमातृभाषा माध्यमेन चिकित्सा अभियांत्रिक विषयान् पाठयन्ति, तर्हि भारतदेशः हिन्दी भाषा माध्यमेन एतान् विषयान् कथं न पाठयितुं शक्नोति, अर्थात् नूनं पाठयितुं अर्हति। ध्येयास्पदं वर्तते यत् अस्मिन् वर्षे अभियांत्रिक पाठ्यक्रमं समेत्य चिकित्सकीय विषयाः अपि मातृभाषा माध्यमेन तत्र पाठयिष्यन्ते। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair इत्यस्य चल दूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीयान्वेषणविभागेन देहली कराधान राजस्व नीतौ कथित भ्रष्टाचार प्रकरणे देहल्याः उपमुख्यमंत्री मनीष सिसोदियाः श्वः प्रातःकाले एकादशवादने परिपृच्छार्थम् आहूतोऽस्ति। श्री सिसोदियाः प्रोक्तवान् यत् सः प्रकरणेऽस्मिन् सर्वविध सहयोगाय सन्नद्धो वर्तते। सूचनेयं तेन ट्वीट संदेश माध्यमेन प्रदत्ता। उपराज्यपालस्य विनय कुमार सक्सेना वर्यस्य अनुशंसानुसारं अधिनियमिततानां विषयः निरीक्षण प्रक्रियाधीनो वर्तते। केन्द्रीयान्वेषण विभागेन मनीष सिसोदिया सहितानां पञ्चदशारोपिणां नामानि प्राथमिक्यां सम्मिलितानि सन्ति। राज्य प्रशासनस्य नवीन मद्यपान नीति नियमानां विषये कथित रूपेण उल्लंघनं जातम् आसीत्। तस्मात् कारणात् एवंविधं अन्वेषणं परिपृच्छा च जायते। उत्तरप्रदेश अधीनस्थ सेवा चयन आयोगस्य प्रारंभिक पात्रता परीक्षा प्रकरणे अधुना यावत् उत्तरदात्री समूहस्य 10 जनाः निगडिताः। उत्तरप्रदेशस्य विशेष कार्यावलेन गतदिवसे 8 जनाः निगडिताः आसन्। परीक्षेयं अद्यापि प्रचलत्येव आरोपिणः प्रतिभागिनां सौविध्याय धनराशिं स्वीकृतवन्तः आसन् तथा च प्रतिवर्ते अनुकरणादिकं प्रयच्छन्ति स्म। विशेष कार्यबल मुख्यालयानुसारेण अमेठी जनपदे स्थानीयबलेन अन्य आरोपिद्वयस्य निगडनम् अपि कृतमस्ति। बिहार राज्ये अपि उत्तरदात्री समूहस्य सक्रियता संभाव्यते। रक्षामन्त्री राजनाथ सिंह सबलं प्रोक्तवान् यत् भारतीय सीमानां निरीक्षणं दृढतया क्रियते, तस्माच्च राष्ट्रं सर्वविध आह्वानानां सम्मुखीकरणाय सज्जं वर्तते। आदौ मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य आभासीय माध्यमेन 75वां अन्तर्जालीय वित्तीय यूनिट इति राष्ट्राय समर्पितम्। प्रधानमन्त्री श्रीनरेन्द्रमोदी श्वः नवदेहल्यां भारतीय कृषि अनुसंधान संस्थाने प्रधानमन्त्री कृषक सम्मान सम्मेलनं सम्बोधयिष्यति। मध्यप्रदेश प्रथमं राज्यं संजातं यत्र हिन्दी भाषा माध्यमेन MBBS इत्यस्य पाठ्यक्रमस्य हिन्दी माध्यमेन पुस्तकानां विमोचनं जातम् इति वार्ता।